श्री शिव अभिषेक मंत्राः ओम पयः पृथिव्यां पय ओखधीखु पयो दिव्यन्तरिक्षे पयो धाः पयस्वतीः प्रदिशः सान्तो मह्यां मा कामधेनु समुद्भूतं सर्वेषां जीवनं परम् पावनं यज्ञहेतुश्च पयः स्नानाय गृह्यतां भगवते श्री सांब सदाशिवाय नमः पयः स्नानं समर्पयामि पयः स्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ओम दधिक्राब्णो अकारिखं जिष्णो रस्वस्य वाजिनः सुरभिनो मुखा करत्प्रण आयुगुं खेतारिखत पयसस्तु समुद्भूतं मधुराम्लं शशिप्रभं दध्यानीतं मया देव स्नानार्थं प्रतिगृह्यताम् भगवते श्री सांब सदा शिवाय नमः दधिस्नानं समर्पयामि दधिस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ओम घृतं मेमिक्षे घृतमस्य जो निर्घृते श्रेतो घृतं वस्य धाम अनुख्वधमा वह मादयस्व स्वाहा क्रतम वृखभवक्षि हव्याम मा नवनीत समुत्पन्नम सर्वसंतोषकारकम घृतम तोभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यताम भगवते श्री सांब सदा शिवाय नमः घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ मधुवातारितायते मधुशरन्ति सिन्धवः माध्वीर्नः सन्तोखधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पीता मधुमान्नो वनस्पतिर्मधुमा अस्तु सूर्यः माध्वीर्गावो भवन्तु नः पुष्परेणु समुत्पन्नं सुस्वादु मधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यताम् भगवते श्री सांब सदा शिवाय नमः मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ अपागुं रसमुद्वयस गुं सौर्जे संतगुं समाहितं अपागुं रसस्य जो रसस्तम्बो गृहणाम्युतममुपयाम गृहीतो सिन्द्राय त्वाजुष्टं गृहणाम्येखते जो निरिन्द्राय त्वाजुष्टतमम् इक्षुसारसमुद्भूतां शर्करां पुष्टिदां शुभां मलापहारिकां दिव्यां स्नानार्थं प्रतिगृह्यतां भगवते श्री सांब सदा शिवाय नमः शर्करास्नानं समर्पयामि शर्करास्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ पञ्च नद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरिता
पयोदधिघृतं चैव मधु च शर्करान्वितं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यतां भगवते श्रीसाम्ब सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ अगुं शोनाते अगुं शोः प्रच्यतां परुखापरोः गन्धस्ते सोममवतो मदाय रसो अच्युताः मलयाचलसम्भूता चन्दनेन विमिश्रितम् इदं गन्धोदकस्नानं कुङ्कुमात्तं नुगृह्यतां भगवते श्रीसाम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनाः श्वेताः श्वेताक्षोरुणस्ते रुद्राय पशुपताय कर्णाजामा अवलिप्ता रौद्रा नभो रूपाः पार्जन्याः शुद्धं यत्सलिलं दिव्यं गंगाजलसमं स्मृतं समर्पितं मया भक्त्या शुद्धस्नानाय गृह्यतां भगवते श्रीसाम्ब सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ नमस्ते रुद्रमन्यव उतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनोरघोरापापकाशिनि तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरुमा हिगुंसीः पुरुखं जगता शिवेन वचसा त्वा गिरिशाच्छाब्वदामसि जथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योभिखक अहीश्च सर्वाञ्जं भयन् सर्वाश्च जातो धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रोः सोमङ्गलः जे चैन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहीड ईमहि असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृस्रन्नदृस्रन् नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्त्वानो हन्तेभ्यो करन् नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम्म जाश्च ते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवाङ् उत अनेशन्नस्य जा इखव आभूरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्म परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः अथो ज इखुधिस्तवारे अस्मिन्निधेहिताम् अवतत्य धनुष्ट्वगुं सहस्राक्षशते खुधे
निशीर्जशल्यानां मुखा शिवो नः सोमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यांतव धन्वने मानो महांतमुतमानो अर्भकं मान उक्षंतमुतमान उक्षितं मानो वधीहि पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तो केतनये मान आयुखि मानो गोखु मानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधीरेह विखमन्तः तदमित्वाह वामहे ओम भगवते श्री सांब सदा शिवाय नमः। महाभिषेक स्नानान्ते आचमनीयं जलं समर्पयामि। ओम सदा शिवार्पणमस्तु।